ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तृतीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र ओलडि उत्क्षेपणे इति धातुः पठितः। अयम् ओदित् भवति इति केचन कथयन्ति, अतः ओलण्डयति इत्यादीनि रूपाणि अपि दृष्टानि। ततश्च उकारादिः अपि अयं धातुः वर्तते इति कृत्वा उलण्डयति इत्यादीनि अपि रूपाणि तत्र दृष्टानि। तदनन्तरं लज अपवारणे जल इत्येवम् अपि केचन पठन्ति, अतः जालयति जालयतः जालयन्ति इत्येवमपि अत्र रूपाणि भवन्ति इति च दृष्टं। ततः पीड अवगाहने इति धातुः पठितः। पीड अवगाहने इति धातोः पठनसमये भ्राजभासभाषदीपजीवमीलपीडामन्यतरस्याम् इति सूत्रमपि अस्माभिः पठितम्। येषाम् उपधायाः ह्रस्वो वा स्यात् चङ्परेणौ इति सूत्रस्य अर्थः दृष्टः। अपि पीडत् अपि पीडत् इति इमानि रूपाणि तत्र दृष्टानि। ततः नट अवस्पन्दने इति अग्रिमः धातुः पठितः। अवस्पन्दनं नाम नाट्यं भवति इति तत्र उक्तं मूले एव। अस्य सर्वाणि रूपाणि दृष्टानि। ततः श्रथप्रयत्ने इति अग्रिमः धातुः अस्माभिः पठ्यमानः आसीत्, पठ्यमानः अस्ति च। अस्य धातोः तत्र लटि लिटि च रूपाणि अस्माभिः दृष्टानि। इदानीं तत्र अग्रे अस्य रूपाणि पठनीयानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अपीपिडत् इति अत्र उत्तरखण्डे ह्रस्वः, पूर्वखण्डे तु दीर्घः। ह्रस्वाभावपक्षे तु लघुवरगत्वाभावात् सन्वत्वविरहात् न अभ्यासदीर्घः इति मत्वा आह अपिपीडत् इति। अत्र उत्तरखण्डे दीर्घः, पूर्वखण्डे ह्रस्वः। नट अवस्पन्दन इति। अवस्पन्दनं नाट्यं, नाटयति, अनीनटत्। श्रथप्रयत्ने श्राथयति इति एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः पठितः। समीचीनं। ततः एषः तृतीयः पाठः सम्पन्नः अभूत्। अधुना तावत् अस्माकं क्रमे चुरादिप्रकरणस्यास्य चतुर्थः पाठः आरब्धः भवति। अस्मिन् चतुर्थे पाठे श्रथ इति धातोः एव रूपाणि अस्माभिः पठनीयानि वर्तन्ते। तत्र लुटः आरभ्य रूपाणि वक्तव्यानि सन्ति। तत्र परस्मैपदपक्षे श्राथयिता, श्राथयितारौ, श्राथयितारः, श्राथयितासि, श्राथयितास्थः, श्राथयितास्थ, श्राथयितास्मि, श्राथयितास्वः, श्राथयितास्मः। आत्मनेपदपक्षे श्राथयिता, श्राथयितारौ, श्राथयितारः, श्राथयितासे, श्राथयितासाथे, श्राथयिताध्वे, श्राथयिताहे, श्राथयितास्वहे, श्राथयितास्महे इति इमानि रूपाणि भवन्ति। ततः लृट् लकारः भवति। लृट् लकारस्य परस्मैपदपक्षे श्राथयिष्यति, श्राथयिष्यतः, श्राथयिष्यन्ति, श्राथयिष्यसि, श्राथयिष्यथः, श्राथयिष्यथ, श्राथयिष्यामि, श्राथयिष्यावः, श्राथयिष्यामः।
आत्मनेपदपक्षे श्राद्धयिष्यते श्राद्धयिष्येते श्राद्धयिष्यन्ते श्राद्धयिष्यसे श्राद्धयिष्येथे श्राद्धयिष्यध्वे श्राद्धयिष्ये श्राद्धयिष्यावहे श्राद्धयिष्यामहे। ततः लोटि परस्मैपदपक्षे श्राद्धयतु श्राद्धयतां श्राद्धयतु श्राद्धयतात् श्राद्धयतां श्राद्धयन्तु श्राद्धय श्राद्धयतात् श्राद्धयतं श्राद्धयता श्राद्धय नैव श्राद्धयानि श्राद्धयाव श्राद्धयाम। आत्मनेपदपक्षे तत्र श्राद्धयतां श्राद्धयेतां श्राद्धयन्तां श्राद्धयस्व श्राद्धयेथां श्राद्धयध्वं श्राद्धयै श्राद्धयावहै श्राद्धयामहै। ततः लङः परस्मैपदपक्षे अश्राद्धयत् अश्राद्धयेतां नैव अश्राद्धयताम् अश्राद्धयन् अश्राद्धयः अश्राद्धयतम् अश्राद्धयत अश्राद्धयम् अश्राद्धयाव अश्राद्धयाम। आत्मनेपदपक्षे अश्राद्धयत अश्राद्धयेताम् अश्राद्धयन्त अश्राद्धयथाः अश्राद्धयेथाम् अश्राद्धयध्वम् अश्राद्धये अश्राद्धयावहि अश्राद्धयामहि। ततः विधिलिङ्लकारे परस्मैपदपक्षे श्राद्धयेत् श्राद्धयेयातां नैव श्राद्धयेतां श्राद्धयेयुः श्राद्धयेः श्राद्धयेतं श्राद्धयेत खलु श्राद्धयेयं श्राद्धयेव श्राद्धयेम। आत्मनेपदपक्षे श्राद्धयेत श्राद्धयेयातां श्राद्धयेरन् श्राद्धयेथाः श्राद्धयेयाथां श्राद्धयेध्वं श्राद्धयेय श्राद्धयेवहि श्राद्धयेमहि। आशीलिङ्गि परस्मैपदपक्षे श्राद्ध्यात् श्राद्ध्यास्तां श्राद्ध्यासुः श्राद्ध्याः श्राद्ध्यास्तं श्राद्ध्यास्त श्राद्ध्यासं श्राद्ध्यास्व श्राद्ध्यास्म। आत्मनेपदपक्षे श्राद्धैषीष्ट श्राद्धैषीयास्तां श्राद्धैषीरन् श्राद्धैषीष्ठाः श्राद्धैषीयास्थां श्राद्धैषीध्वं श्राद्धैषीय श्राद्धैषीवहि श्राद्धैषीमहि। समीचीनं। ततः लुङि विशेषं कथयति व्याख्याता अशिश्रथत् अशिश्रथत् इति परस्मैपदपक्षे अशिश्रथता इति आत्मनेपदपक्षे कथयति सन्वत्वविधौ अनेकहल्व्यवधाने अपि लघुपरकत्वं न विरुध्यते। कुतः अतस्मृदृत्वर इति इत्वापवादस्य अत्वस्य विधानात् लिङ्गात् तत् अग्रे पठिष्यते। अन्यथा अपप्रथत् इत्यादौ अनेकहल्व्यवधानात् लघुपरत्वाभावादेव इत्व अप्रसक्त्या किन्तेन इति उच्यते। अतः प्रकृते अनेकहल्व्यवधाने सत्यपि लघुपरकत्वं भवत्येव। अतः तदाश्रितानि अन्यानि कार्याणि च भवन्त्येव। अतः अशिश्रथत् अशिश्रथताम् अशिश्रथन् अशिश्रथः अशिश्रथतम् अशिश्रथत अशिश्रथम् अशिश्रथाव अशिश्रथाम इति परस्मैपदपक्षे। आत्मनेपदपक्षे अशिश्रथता अशिश्रथेताम् अशिश्रथन्त अशिश्रथथाः अशिश्रथेत्थाम् अशिश्रथध्वम् अशिश्रथे अशिश्रथावहि अशिश्रथामहि इति इमानि रूपाणि भवन्ति। ततः लृङ्लकारः अग्रे भवति। तस्य लृङ्लकारस्य रूपाणि अस्माभिः पठनीयानि वर्तन्ते। तत्र परस्मैपदपक्षे अश्राद्धयिष्यत् अश्राद्धयिष्यताम् अश्राद्धयिष्यन् अश्राद्धयिष्यः अश्राद्धयिष्यतम् अश्राद्धयिष्यत अश्राद्धयिष्यम् अश्राद्धयिष्याव अश्राद्धयिष्याम। आत्मनेपदपक्षे
अश्राथयिष्यत अश्राथयिष्येताम् अश्राथयिष्यन्त अश्राथयिष्यः अश्राथयिष्येथाम् अश्राथयिष्यध्वम् अश्राथयिष्ये अश्राथयिष्यावहि अश्राथयिष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक् ततः अग्रिमः धातुः द्रष्टव्यः वर्तते। बधसंयमने इति संयमनार्थकः एषः अग्रिमः धातुः भवति। आम्, अत्र व्याख्याता न किमपि कथयति, अस्माभिः रूपाणि वक्तव्यानि। तत्र लटि परस्मैपदपक्षे बाधयति बाधयतः बाधयन्ति बाधयसि बाधयत्थः बाधयथ बाधयामि बाधयावः बाधयामः इति इमानि रूपाणि। आत्मनेपदपक्षे बाधयते बाधयेते बाधयन्ते बाधयसे बाधयेथे बाधयध्वे बाधये बाधयावहे बाधयामहे। ततः लिट्लकारे परस्मैपदपक्षे बाधयाञ्चकार बाधयाञ्चक्रतुः बाधयाञ्चक्रुः बाधयाञ्चकर्थ बाधयाञ्चकृत्थुः बाधयाञ्चक्र बाधयाञ्चकार बाधयाञ्चक्रुव बाधयाञ्चक्रुव बाधयाञ्चक्रुम। ततः भुवः अनुप्रयोगे बाधयां बभूव बाधयां बभूवतुः बाधयां बभूवुः बाधयां बभूविथ बाधयां बभूवत्थुः बाधयां बभूव बाधयां बभूव बाधयां बभूविव बाधयां बभूविम। समीचीनम्। ततः असः अनुप्रयोगे बाधयामास बाधयामासतुः बाधयामासुः बाधयामासिथ बाधयामासथुः बाधयामास बाधयामास बाधयामासिव बाधयामासिम। आत्मनेपदपक्षे बाधयाञ्चक्रे बाधयाञ्चक्राते बाधयाञ्चक्रिरे बाधयाञ्चक्रुषे बाधयाञ्चक्राथे बाधयाञ्चक्रुड्वे बाधयाञ्चक्रे बाधयाञ्चक्रुवहे बाधयाञ्चक्रुमहे इति इमानि रूपाणि भवन्ति। ततः लुटि परस्मैपदपक्षे बाधयिता बाधयितारौ बाधयितारः बाधयितासे बाधयितासाथे बाधयिताध्वे बाधयिताहे बाधयितास्वहे बाधयितास्महे। ततः अग्रे भवति नैव एवम् आत्मनेपदपक्षे रूपाणि उक्तानि खलु, सत्यम्। इदानीं लृट्लकारः भवति, तत्र परस्मैपदपक्षे बाधयिष्यति बाधयिष्यतः बाधयिष्यन्ति बाधयिष्यसि बाधयिष्यथः बाधयिष्यथ बाधयिष्यामि बाधयिष्यावः बाधयिष्यामः। आत्मनेपदपक्षे बाधयिष्यते बाधयिष्येते बाधयिष्यन्ते बाधयिष्यसे बाधयिष्येथे बाधयिष्यध्वे बाधयिष्ये बाधयिष्यावहे बाधयिष्यामहे। लोट्लकारे परस्मैपदपक्षे बाधयतु बाधयतात् बाधयतां बाधयन्तु बाधय बाधयतं बाधयत बाधय बाधयतात् बाधयतं बाधयत बाधयानि बाधयाव बाधयाम। आत्मनेपदपक्षे बाधयतां बाधयेतां बाधयन्तां बाधयस्व बाधयेथां बाधयध्वं बाधयै बाधयावहै बाधयामहै। ततः लङ्लकारे परस्मैपदपक्षे अबाधयत् अबाधयत्ताम् अबाधयन् अबाधयः अबाधयतम् अबाधयत अबाधयम् अबाधयाव अबाधयाम। आत्मनेपदपक्षे अबाधयत अबाधयेताम् अबाधयन्त अबाधयत्थाः अबाधयेथाम् अबाधयध्वम् अबाधये अबाधयावहि अबाधयामहि। विधिलिङ्गकारे परस्मैपदपक्षे बाधयेत् बाधयेतां बाधयेयुः बाधयेः बाधयेतं बाधयेत बाधयेयं बाधयेव बाधयेम। आत्मनेपदपक्षे बाधयेत बाधयेयातां बाधयेरन् बाधयेथाः बाधयेयाथां बाधयेध्वं
बाधयेय बाधयेवहि बाधयेमहि। ततः आशीलिङ्गलकारे परस्मैपदपक्षे बाध्यात् बाध्यास्तां बाध्यासुः बाध्याः बाध्यास्तं बाध्यास्ता बाध्यासं बाध्यास्व बाध्यास्म। आत्मनेपदपक्षे बाधयिषीष्ट बाधयिषीयास्तां बाधयिषीरन् बाधयिषीष्ठाः बाधयिषीयास्थां बाधयिषीढ्वं बाधयिषीय बाधयिषीवहि बाधयिषीमहि। तदनन्तरं लुङ्लकारः भवति, तस्य परस्मैपदपक्षे अबीबधत् अबीबधताम् अबीबधन् अबीबधः अबीबधतम् अबीबधत अबीबधम् अबीबधाव अबीबधाम। आत्मनेपदपक्षे अबीबधत अबीबधताम् अबीबधन्त अबीबधत्थाः अबीबधेत्थाम् अबीबधध्वम् अबीबधे अबीबधावहि अबीबधामहि। सर्वत्र बी इति दीर्घः। ततः लृङ्लकारे परस्मैपदपक्षे अबाधयिष्यत् अबाधयिष्येताम् अबाधयिष्यन् नैव अबाधयिष्यत् अबाधयिष्यताम् अबाधयिष्यन्त अबाधयिष्यन् अबाधयिष्यः अबाधयिष्येताम् नैव अबाधयिष्यः अबाधयिष्यतम् अबाधयिष्यत अबाधयिष्यम् अबाधयिष्यावः अबाधयिष्याव अबाधयिष्याम। सम्यक्। आत्मनेपदपक्षे अबाधयिष्यत अबाधयिष्येताम् अबाधयिष्यन्त अबाधयिष्यथाः अबाधयिष्येथाम् अबाधयिष्यध्वम् अबाधयिष्ये अबाधयिष्यावहि अबाधयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे कथयति मूले बन्ध इति चान्द्रः चन्द्राचार्यः एतं धातुं बन्ध इति रूपेणापि पठति। एवं किल? तथा चेत् उपधा वृद्धिः न भविष्यति इति तु विशेषः अस्ति। तथा चेत् लटि परस्मैपदे बन्धयति बन्धयतः बन्धयन्ति बन्धयसि बन्धयथः बन्धयथ बन्धयामि बन्धयावः बन्धयामः। आत्मनेपदपक्षे बन्धयते बन्धयेते बन्धयन्ते बन्धयसे बन्धयेथे बन्धयध्वे बन्धये बन्धयावहे बन्धयामहे इति इमानि रूपाणि भवन्ति। ततः तत्र लिट्लकारे परस्मैपदपक्षे आम् बन्धयान् चकार बन्धयान् चक्रतुः बन्धयान् चक्रुः बन्धयान् बन्धयान् चकर्थ बन्धयान् चक्रथुः बन्धयान् चक्रुः बन्धयान् चकार बन्धयान् चकर बन्धयान् चक्रुः बन्धयान् चक्रुम। सम्यक्। ततः भुवः अनुप्रयोगे बन्धयां बभूव बन्धयां बभूवतुः बन्धयां बभूवुः बन्धयां बभूविथ बन्धयां बभूवथुः बन्धयां बभूव बन्धयां बभूव बन्धयां बभूविव बन्धयां बभूविम इति इमानि रूपाणि भवन्ति। ततः असः अनुप्रयोगे बन्धयामास बन्धयामासतुः बन्धयामासुः बन्धयामास बन्धयामासिथ बन्धयामासथुः बन्धयामास बन्धयामास बन्धयामासिव बन्धयामासिम। तदनन्तरं आत्मनेपदपक्षे बन्धयान् चक्रे बन्धयान् चक्राते बन्धयान् चक्रिरे बन्धयान् चक्रुषे बन्धयान् चक्राथे बन्धयान् चक्रिध्वे बन्धयान् चक्रे बन्धयान् चक्रुवहे बन्धयान् चक्रुमहे। एवं खलु। ततः
अग्रे पठनीयम्। आम्, लुट्लकारः परस्मैपदपक्षे बन्धयिता बन्धयितारो बन्धयितारः बन्धयितासि बन्धयितास्थः बन्धयितास्थ बन्धयितास्मि बन्धयितास्वः बन्धयितास्मः। आत्मनेपदपक्षे बन्धयिता बन्धयितारो बन्धयितारः बन्धयितासे बन्धयितासाथे बन्धयिताद्वे बन्धयिताहे बन्धयितास्वहे बन्धयितास्महे। ततः लृट्लकारे परस्मैपदपक्षे बन्धयिष्यति बन्धयिष्यतः बन्धयिष्यन्ति बन्धयिष्यसि बन्धयिष्यत्थः बन्धयिष्यथ बन्धयिष्यामि बन्धयिष्यावः बन्धयिष्यामः। आत्मनेपदपक्षे बन्धयिष्यते बन्धयिष्येते बन्धयिष्यन्ते बन्धयिष्यसे बन्धयिष्येथे बन्धयिष्यध्वे बन्धयिष्ये बन्धयिष्यावहे बन्धयिष्यामहे। ततः तत्र लोट्लकारे परस्मैपदपक्षे परस्मैपदपक्षे बन्धयतु बन्धयतात् बन्धयतां बन्धयन्तु बन्धय बन्धयतात् बन्धयतं बन्धयत बन्धय बन्धयै बन्ध नैव बन्धयानि बन्धयाव बन्धयाम। आत्मनेपदपक्षे बन्धयतात् नैव आत्मनेपदपक्षे बन्धयतां बन्धयेतां बन्धयन्तां बन्धयस्व बन्धयेथां बन्धयध्वं बन्धयै बन्धयावहै बन्धयामहै। एवं किल। ततः लङ्लकारे परस्मैपदपक्षे अबन्धयत् अबन्धयताम् अबन्धयन् अबन्धयः अबन्धयतम् अबन्धयत अबन्धयम् अबन्धयाव अबन्धयाम। आत्मनेपदपक्षे अबन्धयत अबन्धयेताम् अबन्धयन्त अबन्धयथाः अबन्धयेथाम् अबन्धयध्वम् अबन्धये अबन्धयावहि अबन्धयामहि। ततः विधिलिङ्गकारे परस्मैपदपक्षे बन्धयेत् बन्धयेतां बन्धयेयुः बन्धयेः बन्धयेतं बन्धयेत बन्धयेयं बन्धयेव बन्धयेम। ततः आत्मनेपदपक्षे बन्धयेत बन्धयेयातां बन्धयेयुः नैव बन्धयेरन् बहुवचने बन्धयेथाः बन्धयेयाथां बन्धयेध्वं बन्धयेय बन्धयेवहि बन्धयेमहि। एवं खलु। तदनन्तरं आशीर्लिङ्गकारे तदेव प्रकृते नकारस्य लोपः भवति। अतः बध्यात् बध्यास्तां बध्यासुः बध्याः बध्यास्तं बध्यास्त बध्यासं बध्यासु बध्यास्म। यतोहि अयम् इदित् नास्ति धातुः अनिदिताम् इत्युक्तं खलु। अस्तु। आत्मनेपदपक्षे बन्धैशीष्ट बन्धैषीयास्तां बन्धैषीरन् बन्धैशीष्ठाः बन्धैषीयास्थां बन्धैषीध्वं बन्धैषीय बन्धैषीवहि बन्धैषीमहि। लुङ्लकारे परस्मैपदपक्षे अवबन्धत् अवबन्धताम् अवबन्धन् अवबन्धः अवबन्धतम् अवबन्धत अवबन्धम् अवबन्धाव अवबन्धाम। आत्मनेपदपक्षे अवबन्धत अवबन्धेताम् अवबन्धन्त अवबन्धथाः अवबन्धेथाम् अवबन्धध्वम् अवबन्धे अवबन्धावहि अवबन्धामहि। दृङि परस्मैपदपक्षे अबन्धयिष्यत् अबन्धयिष्येतां नैव अबन्धयिष्यताम् अबन्धयिष्यन् अबन्धयिष्यः अबन्धयिष्येत् अबन्धयिष्यतम् अबन्धयिष्यत अबन्धयिष्यम् अबन्धयिष्याव अबन्धयिष्याम। आत्मनेपदपक्षे अबन्धयिष्यत अबन्धयिष्येताम् अबन्धयिष्यन्त अबन्धयिष्यथाः अबन्धयिष्येथाम् अबन्धयिष्यध्वम् अबन्धयिष्ये अबन्धयिष्यावहि अबन्धयिष्यामहि इति इमानि रूपाणि च अत्र भवन्ति। बन्धधातोः सम्बद्धानि इमानि एव रूपाणि तत्र भवन्ति। अस्तु। अधुना अग्रे के विशेषाः सन्ति इति द्रष्टव्यम्। अग्रे धातुः
अन्यः उच्यमानः अस्ति। आम्, सः च वर्तते पृपूरणे। पूरणार्थकः अयम् अग्रिमः धातुः भवति। पृपूरणे इत्यस्य धातोः रूपाणि वक्तव्यानि सन्ति। तत्र अग्रे मूले दृश्यते पारयति, परन्तु व्याख्याता किं कथयन्नस्ति इति पश्यामः। व्याख्यात्रा उच्यमानमस्ति, ननु ह्रस्वान्तः एव अयं धातुः निर्दिश्यताम्। तावतैव पारयतीत्यादिसिद्धेः। एवं खलु? तावता एव पारयति इत्यादीनां रूपाणां सिद्धिः भविष्यति वा न वा? यदि पृपूरणे इत्यपि कथ्येत, यतोहि वृद्धिः भविष्यति खलु। न च निजभावपक्षे परिता परिष्यति इत्यत्र इडर्थं दीर्घोच्चारणं ऋदन्तत्वे अनिट्कत्वप्रसङ्गात् इति वाच्यं। चुरादिणिचः नित्यत्वेन ततः निजभावस्य शशशृङ्गायमाणत्वात्। अवगतं वा? अपि च मुख्यः विषयः अस्ति एषः यदत्र उच्यमानमस्ति, अवधानेन बुद्धौ स्थापनीयः विषयः। नाम अत्र दीर्घपाठे तत्र ऊदृदन्तैः इत्यादि नियमकारणात् तत्र कः नियमः कृतः? नाम ऊदृदन्तैः, नाम तत्र प्रथमकारिकायां ये विषयाः परिगणिताः, नाम ये धातवः परिगणिताः, तान् धातून् विहाय अन्ये ये भवन्ति धातवः ते निहताः स्मृताः इति खलु उच्यते तत्र, नाम अनुदात्ताः स्मृताः। तर्हि ऋकारान्तः तु दीर्घऋकारान्तेषु नान्तर्भवन्ति। अतः अयं ऋकारान्तः अनिट् स्यात्। अनिट्कत्वात् तर्हि पुनः परिता परिष्यति इत्यादयः प्रयोगाः न स्युः। क्व? निजभावपक्षे इति खलु उच्यते। पश्यन्तु, निजभावपक्षे परिता परिष्यति इत्यत्र इड्विधानार्थं दीर्घोच्चारणं, नाम तत्रापि इड्विधानं भवतु इत्यर्थं दीर्घोच्चारणं। ऋदन्तत्वे अनिट्कत्वप्रसङ्गात्, नाम ऋदन्तत्वे सति तु एषः धातुः अनिट्कत्वं भजते एव खलु। नाम णिचः अभावपक्षे, णिच् यस्मिन् पक्षे अस्ति तत्र तु अनेकाच्त्वात् तत्र इट् भवत्येव। चुरादिभ्यः च णिच् नित्यः। णिच् साहित्येनैव वस्तुतः चुरादीनां धातूनाम् अस्तित्वं। णिच्सहितः एव णिच्सहिताः एव चुरादयः उपदिष्टाः इत्येव चिन्तनीयम्। एवं खलु? परन्तु निजभावपक्षे तु अनिट्कत्वं न भवेत्, अतः दीर्घोच्चारणम् इति न वक्तव्यम् इति उच्यते। कथयति? चुरादिणिचः नित्यत्वेन ततः निजभावस्य शशृङ्गायमाणत्वात्। चुरादिणिच् तु नित्यः अस्ति भोः, निजभावः कुतः? सः तु शशृङ्गायते। एवं खलु? नाम इत्यत आह। अतः कथयति किं? दीर्घोच्चारणं णिचः पाक्षिकत्वे लिङ्गम् इति। तथापि दीर्घोच्चारणं कृतं, तद् कृतं चेत् तद् ज्ञापयति यत् णिचः पाक्षिकत्वम् अस्य धातोः भवति इति भावः। कस्य? पृधातोरिति शेषः इति व्याख्याता कथयति। णिचः पाक्षिकत्वे तु परिता इत्यादौ, इत्यदौ इति जातमस्ति, तत्र आकारः योजनीयः। इत्यादौ पर्ता इत्यादिवारणाय दीर्घोच्चारणम् अर्थवत् इति भावः। एवं खलु? कथयति? एवं ह्रस्वान्तत्वे अपि परिता इत्यादौ इट् कुतो न स्याद् इत्यत आह। तद्धि सेट्कत्वाय, तद्धि सेट्कत्वाय, नाम हि यतः तद्दीर्घोच्चारणं परिता इत्यादौ सेट्कत्वार्थं ऋदन्तत्वे तु इण् न स्यात्। कुतः? तदेव ऊदृदन्तैः इत्यनिट्कारिकासु ऋदन्तस्य परिदासेन ऋदन्तस्य अनिट्कत्व अवगमात् इति भावः। एवं खलु?
अग्रे कथयति ननु प्रूधातोः णिचः पाक्षिकत्वज्ञापनस्य किं फलं मानव श्नुविकरणपठिताभ्यां प्रूधातुभ्यां परिता इत्यादिसिद्धेः इत्यत आह एवञ्चेति मूले एवञ्च पृणातिपिपर्तिभ्यां परिता परीता इत्यादिसिद्धावपि परतिपरतः इत्यादिसिद्धिः फलं नाम कथयति उक्तरीत्या प्रूधातोः णिचः पाक्षिकत्वेपि ज्ञापिते सतीत्यर्थः परतीति उदोष्ठ्यपूर्वस्य इत्युत्पन्नं तु न भवति पराभ्यां गुणवृद्धिभ्यां बाधादिति भावः ऊर्जबलेति अस्तु अग्रिमः धातुः आरब्धः वर्तते अत्र सैद्धान्तिकः विषयः ज्ञातः एवञ्च प्रकृते णिचः पक्षे एकानि रूपाणि भविष्यन्ति णिजभावपक्षे च अपराणि रूपाणि अत्र भविष्यन्ति सर्वविधानि अपि रूपाणि वयं वदिष्यामः तत्र आदौ णिचः पक्षे एव रूपाणि अत्र कथयेम तत्र पारयति पारयतः पारयन्ति पारयसि पारयथः पारयथ पारयामि पारयावः पारयामः इति लटि परस्मैपदे पारयते पारयेते पारयन्ते पारयसे पारयेथे पारयध्वे पारये पारयावहे पारयामहे इति आत्मनेपदपक्षे रूपाणि भवन्ति लिटि तत्र परस्मैपदपक्षे पारयाञ्चकार पारयाञ्चक्रतुः पारयाञ्चक्रुः पारयाञ्चकर्थ पारयाञ्चक्रतुः पारयाञ्चक्र पारयाञ्चकार पारयाञ्चकर पारयाञ्चकृव पारयाञ्चकृम आत्मनेपदपक्षे पारयाञ्चक्रे पारयाञ्चक्राते पारयाञ्चक्रिरे पारयाञ्चकृषे पारयाञ्चक्राथे पारयाञ्चकृध्वे पारयाञ्चक्रे पारयाञ्चकृवहे पारयाञ्चकृमहे परस्मैपदपक्षे भुवः अनुप्रयोगे असः अनुप्रयोगे रूपाणि वक्तुम् अवशिष्टानि तानि अपि वदामः पारयां बभूव पारयां बभूवतुः पारयां बभूवुः पारयां बभूविथ पारयां बभूवथुः पारयां बभूव पारयां बभूव पारयां बभूविव पारयां बभूविम सम्यक् ततः असः अनुप्रयोगे पारयामास पारयामासत्तुः पारयामासुः पारयामासिथ पारयामासत्थुः पारयामास पारयामास पारयामासिव पारयामासिम लुटि परस्मैपदपक्षे पारयिता पारयितारौ पारयितारः पारयितासि पारयितास्थः पारयितास्था पारयितास्मि पारयितास्वः पारयितास्मः आत्मनेपदपक्षे पारयितासि पारयिता पारयितारौ पारयितारः पारयितासे पारयितासाथे पारयिताध्वे पारयिताहे पारयितास्वहे पारयितास्महे एवं खलु ततः लृटि परस्मैपदपक्षे पारयिष्यति पारयिष्यतः पारयिष्यन्ति पारयिष्यसि पारयिष्यथः पारयिष्यथ पारयिष्यामि पारयिष्यावः पारयिष्यामः एवं खलु ततः अग्रे आत्मनेपदपक्षे पारयिष्यते पारयिष्येते पारयिष्यन्ते पारयिष्यसे पारयिष्येथे पारयिष्यध्वे पारयिष्ये पारयिष्यावहे पारयिष्यामहे इति इमानि रूपाणि भवन्ति ततः लोटि परस्मैपदपक्षे पारयतु पारयतात् पारयतु पारयतात् पारयतां पारयन्तु पारय पारयतात् पारयतं पारयत
पारयाणि पारयाव पारयाम। आत्मनेपदपक्षे पारयतां पारयेतां पारयन्तां पारयस्व पारयेथां पारयध्वं पारयै पारयावहै पारयामहै। ततः लङि परस्मैपदपक्षे अपारयत् अपारयेताम् अपारयन् अपारयत् अपारयताम् अपारयन् अपारयः अपारयतम् अपारयत अपारयम् अपारयाव अपारयाम। आत्मनेपदपक्षे अपारयत अपारयेताम् अपारयन्त अपारयथाः अपारयेथाम् अपारयध्वम् अपारये अपारयावहि अपारयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे पारयेत् पारयेतां पारयेयुः पारयेः पारयेतं पारयेत पारयेयं पारयेव पारयेम। आत्मनेपदपक्षे पारयेत पारयेयातां पारयेरन् पारयेथाः पारयेयाथां पारयेध्वं पारयेय पारयेवहि पारयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे पार्यात् पार्यास्तां पार्यासुः पार्याः पार्यास्तं पार्यास्त पार्यासं पार्यास्व पार्यास्म। आत्मनेपदपक्षे पारयिषीष्ट पारयिषीयास्तां पारयिषीरन् पारयिषीष्ठाः पारयिषीयास्थां पारयिषीढ्वं पारयिषीय पारयिषीवहि पारयिषीमहि। ततः लङि परस्मैपदपक्षे अपीपरत् अपीपरताम् अपीपरन् अपीपरः अपीपरतम् अपीपरत अपीपरम् अपीपराव अपीपराम। आत्मनेपदपक्षे अपीपरत अपीपरेताम् अपीपरन्त अपीपरथाः अपीपरेथाम् अपीपरध्वम् अपीपरे अपीपरावहि अपीपरामहि। लृङ्लकारे परस्मैपदपक्षे अपारयिष्यत् अपारयिष्यताम् अपारयिष्यन् अपारयिष्यः अपारयिष्यतम् अपारयिष्यत अपारयिष्यम् अपारयिष्याव अपारयिष्याम। ततः आत्मनेपदपक्षे अपारयिष्यत अपारयिष्येताम् अपारयिष्यन्त अपारयिष्यथाः अपारयिष्येथाम् अपारयिष्यध्वम् अपारयिष्ये अपारयिष्यावहि अपारयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः प्रकृते पक्षे नाम निजभावपक्षे अपि रूपाणि भवन्ति इति सिद्धान्तः अस्माभिः पठितः। अतः तानि रूपाणि अपि वदामः। तत्र तु परस्मैपदरूपाणि एव। एवं खलु। यतोहि णिचि सति एव णिचश्च इति उच्यते खलु। अतः परति परतः परन्ति परसि परथः परथा परामि परावः परामः। लिटि पपार पप्रतुः एवं खलु। पपार पप्रतुः पप्रुः पपरिथ पप्रथुः पपर पपार पपर पप्रुव पप्रुम। मानवः लुटि परिता परितारौ परितारः परितासि परितास्थः परितास्थः परितास्मि परितास्वः परितास्मः। लृटि परिष्यति परिष्यतः परिष्यन्ति परिष्यसि परिष्यत्थः परिष्यथः परिष्यामि परिष्यावः परिष्यामः। लोटि परतु परतात् परतां परन्तु परपरतात् परतं परत पराणि पराव पराम। लोटि नैव लङि अपरत् अपरताम् अपरन् अपरः अपरतम् अपरत अपरम् अपराव अपराम। विधिलिङि परेत् परेतां परेयुः परेः परेतं परेत परेयं परेव परेम। आशीर्लिङि पर्यात् पर्यास्तां पर्यासुः पर्याः पर्यास्तं पर्यास्त पर्यासं पर्यास्व पर्यास्म। लुङि अपारीत् अपारिष्टाम् अपारिषुः अपारीः अपारिष्टम् अपरिष्ट अपरिषम् अपरिष्व अपरिष्म। लृङि अपरिष्यत् अपरिष्यताम् अपरिष्यन् अपरिष्यः अपरिष्यतम् अपरिष्यत अपरिष्यम् अपरिष्याव अपरिष्याम इति इमानि रूपाणि पृपूरणे इति धातोः भवन्ति। ऊर्जबलप्राणनयोः इति अस्ति अग्रिमः धातुः।
अस्य धातोः रूपाणि अस्माभिः पठनीयानि वर्तन्ते। तत्र मूले यद्यपि न किमपि उक्तं, तत्र व्याख्यात्र लुङः विषये कश्चन विशेषः उच्यमानः वर्तते। तं विशेषं वयं लुङि एव द्रक्ष्यामः। सद्यः अस्य धातोः लुङः प्राक्तनानि यानि रूपाणि सम्भवन्ति तानि रूपाणि वदामः। आम्, तत्र लट्लकारे ऊर्जयति, ऊर्जयतः, ऊर्जयन्ति, ऊर्जयसि, ऊर्जयथः, ऊर्जयथ, ऊर्जयामि, ऊर्जयावः, ऊर्जयामः इति परस्मैपदपक्षे भवति। आत्मनेपदपक्षे तत्र ऊर्जयते, ऊर्जयेते, ऊर्जयन्ते, ऊर्जयसे, ऊर्जयेथे, ऊर्जयध्वे, ऊर्जये, ऊर्जयावहे, ऊर्जयामहे इति इमानि च रूपाणि भवन्ति। ततः लिट्लकारे परस्मैपदपक्षे ऊर्जयान् चकार, ऊर्जयान् चक्रतुः, ऊर्जयान् चक्रुः, ऊर्जयान् चकर्थ, ऊर्जयान् चक्रथुः, ऊर्जयान् चक्र, ऊर्जयान् चकार, ऊर्जयान् चकर, ऊर्जयान् चक्रुव, ऊर्जयान् चक्रुम। ततः भुवः अनुप्रयोगे ऊर्जयां बभूव, ऊर्जयां बभूवतुः, ऊर्जयां बभूवुः, ऊर्जयां बभूविव, ऊर्जयां बभूवथुः, ऊर्जयां बभूव, ऊर्जयां बभूव, ऊर्जयां बभूविव, ऊर्जयां बभूविम। असः अनुप्रयोगे ऊर्जयामास, ऊर्जयामासतुः, ऊर्जयामासुः, ऊर्जयामासिथ, ऊर्जयामासथुः, ऊर्जयामास, ऊर्जयामास, ऊर्जयामासिव, ऊर्जयामासिम। आत्मनेपदपक्षे ऊर्जयान् चक्रे, ऊर्जयान् चक्राते, ऊर्जयान् चक्रुवहे, नैव ऊर्जयान् चक्रिरे, ऊर्जयान् चक्रुषे, ऊर्जयान् चक्राथे, ऊर्जयान् चक्रुड्भे, ऊर्जयान् चक्रे, ऊर्जयान् चक्रुवहे, ऊर्जयान् चक्रुमहे। लुटि परस्मैपदपक्षे ऊर्जयिता, ऊर्जयितारौ, ऊर्जयितारः, ऊर्जयितासि, ऊर्जयितास्थः, ऊर्जयितास्थ, ऊर्जयितास्मि, ऊर्जयितास्वः, ऊर्जयितास्मः। ततः आत्मनेपदपक्षे ऊर्जयिता, ऊर्जयितारौ, ऊर्जयितारः, ऊर्जयितासे, ऊर्जयितासाथे, ऊर्जयिताध्वे, ऊर्जयिताहे, ऊर्जयितास्वहे, ऊर्जयितास्महे। ततः लृट्लकारे परस्मैपदपक्षे ऊर्जयिष्यति, ऊर्जयिष्यतः, ऊर्जयिष्यन्ति, ऊर्जयिष्यसि, ऊर्जयिष्यथः, ऊर्जयिष्यथ, ऊर्जयिष्यामि, ऊर्जयिष्यावः, ऊर्जयिष्यामः। आत्मनेपदपक्षे ऊर्जयिष्यते, ऊर्जयिष्येते, ऊर्जयिष्यन्ते, ऊर्जयिष्यसे, ऊर्जयिष्येथे, ऊर्जयिष्यध्वे, ऊर्जयिष्ये, ऊर्जयिष्यावहे, ऊर्जयिष्यामहे। ततः लोटि परस्मैपदपक्षे ऊर्जयतु, ऊर्जयतात्, ऊर्जयताम्, ऊर्जयन्तु, ऊर्जय, ऊर्जयतात्, ऊर्जयतम्, ऊर्जयत, ऊर्जयानि, ऊर्जयाव, ऊर्जयाम। आत्मनेपदपक्षे ऊर्जयताम्, ऊर्जयेताम्, ऊर्जयन्ताम्, ऊर्जयस्व, ऊर्जयेथाम्, ऊर्जयध्वम्, ऊर्जयै, ऊर्जयावहै, ऊर्जयामहै इति इमानि रूपाणि भवन्ति। आम्, इदानीं लङ्लकारः स्मर्तव्यः। आटश्च आडजादीनाम् आटश्च इति उभयं स्मर्तव्यं। लङ्लकारे परस्मैपदे और्जयत्, और्जये, और्जयताम्, और्जयन्, और्जयः, और्जयतम्, और्जयत, और्जयम्, और्जयाव, और्जयाम। आत्मनेपदपक्षे और्जयत, और्जयेताम्, और्जयन्त, और्जयथाः, और्जयेथाम्, और्जयध्वम्, और्जये, और्जयावहि, और्जयामहि। विधिलिङ्गि परस्मैपदपक्षे ऊर्जयेत्, ऊर्जयेताम्, ऊर्जयेयुः, ऊर्जयेः, ऊर्जयेतम्, ऊर्जयेत, ऊर्जयेयम्, ऊर्जयेव, ऊर्जयेम। आत्मनेपदपक्षे ऊर्जयेत, ऊर्जयेयाताम्, ऊर्जयेरन्, ऊर्जयेथाः, ऊर्जयेयाथाम्, ऊर्जयेध्वम्, ऊर्जयेय, ऊर्जयेवहि, ऊर्जयेमहि।
ततः आशीर्लिङ्गि परस्मैपदपक्षे ऊर्जात् ऊर्जास्ताम् ऊर्जासुः ऊर्जाः ऊर्जास्तम् ऊर्जास्त ऊर्जासम् ऊर्जास्व ऊर्जास्म। आत्मनेपदपक्षे ऊर्जयीषीष्ट ऊर्जयीषीयास्ताम् ऊर्जयीषीरन् ऊर्जयीषीष्ठाः ऊर्जयीषीयास्ताम् ऊर्जयीषीध्वम् ऊर्जयीषीय ऊर्जयीषीवहि ऊर्जयीषीमहि। समीचीनम्। इदानीं लुङि व्याख्यात्र पूर्वं भ्वादिगणे पठिताः ये विचाराः तान् विचारान् आदाय अत्र उच्यमानं वर्तते। कथयति सन्वल्लघुनि चङ्परेण ग्लोपेति सूत्रं द्वेधः व्याख्यातं प्राक् प्राक् नाम भ्वादिगणे भवन्तः स्मरेयुः। तत्र चङि क्षन्तव्यः तत्र चङि नन्द्राः संयोगादयः इति निषेधात् जि इति णिजन्तस्य द्वित्वे उत्तरखण्डे चङ्परेणौ लघोरभावात् प्रथमव्याख्याने अभ्यासस्य तथाविधलघुपरकत्वविरहात् सन्वत्वविरहात् न अभ्यासदीर्घः। अतः और्जिजत् इत्यादीनि रूपाणि भवन्ति। और्जिजत् और्जिजताम् और्जिजन् एवं खलु। और्जिजः और्जिजतम् और्जिजत और्जिजम् और्जिजाव और्जिजाम। आत्मनेपदपक्षे और्जिजता और्जिजेताम् और्जिजन्त और्जिजथाः और्जिजेथाम् और्जिजध्वम् और्जिजे और्जिजावहि और्जिजामहि। ततः क्षन्तव्यः अग्रे कथयति द्वितीयव्याख्याने तु चङ्परेणौ यदङ्गम् ऊर्ज् इत्येतत् तदीयस्य अभ्यासस्य चङमादाय वा णिचं लुप्तमादाय वा चङमादाय वा णिचं लुप्तम् अर्थात् लुप्तं णिचमादाय वा लघुपरकत्वाभावात् अभ्यासस्य दीर्घः। अतः और्जीजत् पक्षे एवं रूपाणि भविष्यन्ति। और्जीजत् और्जीजताम् और्जीजन् और्जीजः और्जीजतम् और्जीजता और्जीजम् और्जीजाव और्जीजाम एवं खलु। पक्षे नाम आत्मनेपदपक्षे और्जीजत और्जीजेताम् और्जीजन्त और्जीजथाः और्जीजेथाम् और्जीजध्वम् और्जीजे और्जीजावहि और्जीजामहि इति इमानि रूपाणि भवन्ति। अग्रे व्याख्याता कथयति एवमेव एवं जातीयकेषु द्रष्टव्यम्। एवरीत्या अजादयः सन्ति धातवः यत्र एतादृशः प्रसङ्गः उपस्थितः भवति तत्रापि सन्वल्लघुनि चङ्परेण ग्लोपे इति सूत्रस्य द्विधा यद्व्याख्यानं कृतमस्ति तद्विधा व्याख्यानं पुरस्कृत्य अत्र रूपे ईषद्भेदं वयम् अवगच्छेम इति भावः। अग्रे धातुः वर्तते मूले पक्षपरिग्रहे परिग्रहार्थे अयं धातुः भवति। परिग्रहणं नाम ग्रहणम् आदानं स्वीकरणं वा। अस्य रूपाणि कथयामः। तत्र लट्लकारे परस्मैपदे पक्षयति पक्षयतः पक्षयन्ति पक्षयसि पक्षयथः पक्षयथ पक्षयामि पक्षयावः पक्षयामः। आत्मनेपदपक्षे पक्षयते पक्षयेते पक्षयन्ते पक्षयसे पक्षयेथे पक्षयत्थे पक्षये पक्षयावहे पक्षयामहे एवं खलु। ततः लिट्लकारे तत्र परस्मैपदपक्षे पक्षयाञ्चकार पक्षयाञ्चक्रतुः पक्षयाञ्चक्रुः पक्षयाञ्चकर्थ पक्षयाञ्चक्रतुः पक्षयाञ्चक्र पक्षयाञ्चकार पक्षयाञ्चकर पक्षयाञ्चक्रुव पक्षयाञ्चकृम। भुवः अनुप्रयोगे पक्षयां बभूव पक्षयां बभूवतुः पक्षयां बभूवुः पक्षयां बभूविथ पक्षयां बभूवथुः पक्षयां बभूव
पक्षयां बभूव पक्षयां बभूविव पक्षयां बभूविम। असः अनुप्रयोगे पक्षयामास पक्षयामासतुः पक्षयामासुः पक्षयामासिथ पक्षयामासथुः पक्षयामास पक्षयामास पक्षयामासिव पक्षयामासिम। लूटि परस्मैपदपक्षे तत्र पक्षयिता पक्षयितारौ पक्षयितारः पक्षयितासि पक्षयितास्थः पक्षयितास्था पक्षयितास्मि पक्षयितास्वः पक्षयितास्मः। तत्र आत्मनेपदपक्षे पक्षयिता पक्षयितारौ पक्षयितारः पक्षयितासे पक्षयितासाथे पक्षयिताध्वे पक्षयिताहे पक्षयितास्वहे पक्षयितास्महे इत्यादीनि रूपाणि भवन्ति। दृटि परस्मैपदपक्षे पक्षयिष्यति पक्षयिष्यतः पक्षयिष्यन्ति पक्षयिष्यसि पक्षयिष्यर्थः पक्षयिष्यथ पक्षयिष्यामि पक्षयिष्यावः पक्षयिष्यामः खलु। आत्मनेपदपक्षे पक्षयिष्यते पक्षयिष्येते पक्षयिष्यन्ते पक्षयिष्यसे पक्षयिष्येथे पक्षयिष्यध्वे पक्षयिष्ये पक्षयिष्यावहे पक्षयिष्यामहे। लोटि परस्मैपदपक्षे पक्षयतु पक्षयतात् पक्षयतां पक्षयन्तु पक्षय पक्षयतात् पक्षयतं पक्षयत पक्षयाणि पक्षयाव पक्षयाम। आत्मनेपदपक्षे पक्षयतां पक्षयेतां पक्षयन्तां पक्षयस्व पक्षयेथां पक्षयध्वं पक्षयै पक्षयावहै पक्षयामहै। लङि परस्मैपदपक्षे अपक्षयत् अपक्षयताम् अपक्षयन् अपक्षयः अपक्षयतम् अपक्षयत अपक्षयम् अपक्षयाव अपक्षयाम। आत्मनेपदपक्षे अपक्षयता अपक्षयेताम् अपक्षयन्त अपक्षयथाः अपक्षयेथाम् अपक्षयध्वम् अपक्षये अपक्षयावहि अपक्षयामहि। ततः परस्मैपदपक्षे नैव विधिलिङ्गि परस्मैपदपक्षे पक्षयेत् पक्षयेतां पक्षयेयुः पक्षयेः पक्षयेतं पक्षयेत पक्षयेयं पक्षयेव पक्षयेम। आत्मनेपदपक्षे पक्षयेत पक्षयेयातां पक्षयेरन् पक्षयेथाः पक्षयेयाथां पक्षयेध्वं पक्षयेय पक्षयेवहि पक्षयेमहि। आशीलिङ्गि परस्मैपदपक्षे पक्ष्यात् पक्ष्यास्तां पक्ष्यासुः पक्ष्याः पक्ष्यास्तं पक्ष्यास्ता पक्ष्यासं पक्ष्यास्व पक्ष्यास्म। आत्मनेपदपक्षे पक्षैशीष्ट पक्षैषीयास्तां पक्षैषीरन् पक्षैषीष्ठाः पक्षैषीयास्थां पक्षैषीध्वं पक्षैषीय पक्षैषीवहि पक्षैषीमहि। तत्र लुङि परस्मैपदपक्षे अपपक्षत् अपपक्षताम् अपपक्षन् अपपक्षः अपपक्षतम् अपपक्षत अपपक्षम् अपपक्षाव अपपक्षाम। आत्मनेपदपक्षे अपपक्षता अपपक्षेताम् अपपक्षन्त अपपक्षथाः अपपक्षेथाम् अपपक्षध्वम् अपपक्षे अपपक्षावहि अपपक्षामहि। ततः लृङि परस्मैपदपक्षे अपक्षयिष्यत् अपक्षयिष्यताम् अपक्षयिष्यन् अपक्षयिष्यः अपक्षयिष्यतम् अपक्षयिष्यत अपक्षयिष्यम् अपक्षयिष्याव अपक्षयिष्याम। आत्मनेपदपक्षे अपक्षयिष्यत अपक्षयिष्येताम् अपक्षयिष्यन्त अपक्षयिष्यथाः अपक्षयिष्येथाम् अपक्षयिष्यध्वम् अपक्षयिष्ये अपक्षयिष्यावहि अपक्षयिष्यामहि इति इमानि रूपाणि तत्र भवन्ति। ततः अग्रिमः धातुः द्रष्टव्यः। अग्रे धातुः वर्तते वर्ण इति चूर्ण इति च प्रेरणार्थकम् एतद्धातुद्वयं भवति। एवं किल वर्णचूर्णप्रेरणे तत्र वर्ण इति धातोः रूपाणि आदौ वदामः। लटि परस्मैपदे वर्णयति वर्णयतः वर्णयन्ति वर्णयसि वर्णयथः वर्णयथ वर्णयामि वर्णयावः वर्णयामः। आत्मनेपदपक्षे वर्णयते वर्णयेते वर्णयन्ते वर्णयसे वर्णयेथे वर्णयध्वे वर्णये वर्णयावहे वर्णयामहे।
लिटि परस्मैपदे वर्णयाञ्चकार वर्णयाञ्चक्रतुः वर्णयाञ्चक्रुः वर्णयाञ्चकर्थ वर्णयाञ्चक्रतुः वर्णयाञ्चक्र वर्णयाञ्चकार वर्णयाञ्चक्र वर्णयाञ्चकर वर्णयाञ्चक्रुव वर्णयाञ्चक्रिम। भुवः अनुप्रयोगे वर्णयां बभूव वर्णयां बभूवतुः वर्णयां बभूवुः वर्णयां बभूविध वर्णयां बभूवत्थुः वर्णयां बभूव वर्णयां बभूव वर्णयां बभूविव वर्णयां बभूविम। असः अनुप्रयोगे वर्णयामास वर्णयामासतुः वर्णयामासुः वर्णयामासिथ वर्णयामासथुः वर्णयामास वर्णयामास वर्णयामासिव वर्णयामासिम। ततः तत्र लुटि परस्मैपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासि वर्णयितास्थः वर्णयितास्था वर्णयितास्मि वर्णयितास्वः वर्णयितास्मः। आत्मनेपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासे वर्णयितासाथे वर्णयिताध्वे वर्णयिताहे वर्णयितास्वहे वर्णयितास्महे। ततः तृट्लकारे परस्मैपदपक्षे वर्णयिष्यति वर्णयिष्यतः वर्णयिष्यन्ति वर्णयिष्यसि वर्णयिष्यथः वर्णयिष्यथ वर्णयिष्यामि वर्णयिष्यावः वर्णयिष्यामः। आत्मनेपदपक्षे वर्णयिष्यते वर्णयिष्येते वर्णयिष्यन्ते वर्णयिष्यसे वर्णयिष्येथे वर्णयिष्यध्वे वर्णयिष्ये वर्णयिष्यावहे वर्णयिष्यामहे। लोटि परस्मैपदपक्षे वर्णयतु वर्णयतात् वर्णयतां वर्णयन्तु वर्णय वर्णयतात् वर्णयतं वर्णयत वर्णयं वर्णयाव वर्णयाम। एवं नैव वर्णयानि वर्णयाव वर्णयाम। आत्मनेपदपक्षे वर्णयतां वर्णयेतां वर्णयन्तां वर्णयस्व वर्णयेथां वर्णयध्वं वर्णये वर्णयावहि वर्णयामहि। लङि परस्मैपदपक्षे अवर्णयत् अवर्णयताम् अवर्णयन् अवर्णयः अवर्णयतम् अवर्णयत अवर्णयम् अवर्णयाव अवर्णयाम। आत्मनेपदपक्षे अवर्णयता अवर्णयेताम् अवर्णयन्त अवर्णयथाः अवर्णयेथाम् अवर्णयध्वम् अवर्णये अवर्णयावहि अवर्णयामहि। विधिलिङि परस्मैपदपक्षे वर्णयेत् वर्णयेयात एवं वर्णयेत् वर्णयेतां वर्णयेयुः वर्णयेह वर्णयेतं वर्णयेत वर्णयेयं वर्णयेव वर्णयेम। आत्मनेपदपक्षे वर्णयेत वर्णयेयातां वर्णयेयुः नैव वर्णयेरन् वर्णयेथाः वर्णयेयाथां वर्णयेध्वं वर्णयेया वर्णयेवहि वर्णयेमहि। ततः आशीलिङि परस्मैपदपक्षे वर्ण्यात् वर्ण्यास्तां वर्ण्यासुः वर्ण्याः वर्ण्यास्तं वर्ण्यास्त वर्ण्यासं वर्ण्यासो वर्ण्यास्म। आत्मनेपदपक्षे वर्णैषीष्ट वर्णैषीयास्तां वर्णैषीरन् वर्णैषीष्ठाः वर्णैषीयास्तां वर्णैषीध्वं वर्णैषीय वर्णैषीवहि वर्णैषीमहि। लुङि परस्मैपदपक्षे अववर्णत् अववर्णताम् अववर्णन् अववर्णः अववर्णतम् अववर्णत अववर्णम् अववर्णाव अववर्णाम। आत्मनेपदपक्षे अववर्णता अववर्णेताम् अववर्णन्त अववर्णथाः अववर्णेथाम् अववर्णध्वम् अववर्णे अववर्णावहि अववर्णामहि। लुङि परस्मैपदपक्षे नैव लृङि अवर्णयिष्यत् अवर्णयिष्यताम् अवर्णयिष्यन् अवर्णयिष्यः अवर्णयिष्यतम् अवर्णयिष्यत अवर्णयिष्यम् अवर्णयिष्याव अवर्णयिष्याम। आत्मनेपदपक्षे अवर्णयिष्यत अवर्णयिष्येताम् अवर्णयिष्यन्त अवर्णयिष्यथाः अवर्णयिष्येथाम् अवर्णयिष्यध्वम् अवर्णयिष्ये अवर्णयिष्यावहि अवर्णयिष्यामहि इति इमानि रूपाणि वर्णधातोः भवन्ति। चूर्ण इति धातुः अग्रिमः अस्ति समाने एव अर्थे। तद्धातोः रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंहार्यते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिबन्धोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।